ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिम्।